श्री शङ्करराल्य श्री शिवपञ्चाक्षरस्तोत्रं नाहिन्द्रहाराय त्रिलोषनाय भस्माङ्गरागाय दिगम्बराय तस्मै नकाराय नमः शिवाय नाद महेश्वराय मन्दारमुख्य बहुपुष्पशुभूजिताय दस्मै मकाराय नमः शिवाय शिवाय गौरी पदनाब्जवृङ्ग सूर्याय दक्षा स्मरणासदाय श्रीनीलखकण्डाय वृषद्वचाय दस्मैषिकाराय नमः शिवाय वसिष्ठकुम्भोद्भव गौतमार्य मुनीन्द्रदेवार्जित शशिशेखराय चन्द्रार्कवैश्वर नरलोचनाय दस्मै नमः नमसि यज्ञस्वरूपाय चडादराय पिनागहस्ताय चनादनाय दिव्याय देवाय तिगम्बराय तस्मै अकाराय नमः शिवाय पञ्चाक्षरं इदं पुण्यं पञ्च यं पठेत् शिवचन्द्रं निदौ शिवलोगमवाप्नोति शिवने सहम् क्षरं निदं पुण्यं यपडे शिवशन्निदौ शिवलो